दुर्गाशरणरथ महोदयेभ्यः बारम्बारमेव स्वागतं सुस्वागतं विनिवेद्य अत्र ये उपस्थिताः सन्ति तेषां कृते एक एव अनुरोधः, सर्वे सावधानतया अस्य भाषणस्य श्रवणं कुर्वन्तु। वैदिक साहित्ये वैदिक वाङ्मये अद्य प्रभृति ये तत्र सुप्राचीन काले बहु प्राचीन काले वैदिक वाङ्मये कथं विज्ञानम् अन्तर्निहितम् अस्ति सन्निहितम् आसीत् तद् विषये वयं सर्वे पुनः गवेषणां कृत्वा यथा अस्माकं NEP 2020 इत्यस्य क्रियान्वयनं भवति तस्मिन् एतदेव उक्तमस्ति that we have to strike a balance between the ancient Indian knowledge system and modern science. Ancient Indian knowledge system नाम वेदः, modern science नाम तदनुकूलं यत् शास्त्रम् साम्प्रतिक वैज्ञानिकैः प्रस्तुतं फिजिक्स केमिस्ट्री तत्सर्वं कथं वेदेषु विद्यते, मेडिकल साइंस इंजीनियरिंग कथं वेदेषु विद्यते, अंतरिक्ष विज्ञानं कथं वेदेषु विद्यते तत् सर्वम् अस्माभिः आलोचनीयं। दुर्गाशरणरथ महोदयानाम् इदम् आलोचनम् अस्माकं सर्वेषां लाभाय भवतु इति भगवतः जगन्नाथस्य चरणकमलतले मम प्रणतिततिं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्कारः। वयं कृतकृत्याः आचार्याः भवद्भिः बहूनि तथ्यपूर्णानि तथ्यानि अत्र उपस्थापितानि। तत्र सर्व ज्ञानमयो हि सः, अर्थात् वेदे सर्वं निहितमस्ति। वयं जानीमः, अस्माकं संस्कृत पंडिताः कथयन्ति वेदे सर्वं निहितमस्ति, वेदे विज्ञानम् अस्ति। इदानीं समयः सञ्जातः, समयः समागतः प्रमाणीकर्तुम्, अर्थात् वेदे किंभूतं विज्ञानं वर्तते। यदि वयं प्रमाणीकर्तुं पारयामः तर्हि अस्माकं वेदस्य वैज्ञानिकता अत्रैव चरितार्थं भवेत्। अस्तु, इदानीम् अहम् अनुरुन्धे अस्माकं आधारपुरुषान् ये भवन्ति अस्माकं समेषां प्रियाः। तत्र शृङ्गेरी प्रदेशे राजीव गांधी परिसरे केन्द्रीय संस्कृत विश्वविद्यालये वेद भाष्य विभागे ये इदानीं कार्यरताः सन्ति अस्माकं समेषां स्नेहधन्याः आचार्याः दुर्गाशरणरथ महोदयाः इदानीम् अहम् अनुरुन्धे ते तेषां विषयम् उपस्थापयन्तु इति। आचार्याः। ओम अखर्व सर्वमंगला कलाकदम्ब मंजरी रसप्रवाह माधुरी विजृंभणा मधुव्रतम् स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्धकान्तकं तमान्तकान्तकं भजे। सभायै नमः। सभायामस्यां समुपस्थिताः अस्माकं समेषां गुरुचरणाः, येषां तावत् कीर्तिः न केवलं भारतवर्षे अपितु सम्पूर्णे विश्वे दिग्विदिक्षुः प्रकिरति, ते भवन्ति अस्माकं सभाध्यक्षाः आचार्याः हरे कृष्ण शतपथी महोदयाः। तेषां चरणनलिनयोः प्रणतिततिं विनिवेद्य अस्माकम् अस्यां सभायां व्यासश्री ज्ञानदीप व्याख्यानमालायाम् अथवा व्यासश्री परिवारस्य ये तावत् मार्गदर्शक स्वरूपेण अस्माकं सविधे राराजन्ते। आशु कवयः नाना शास्त्रेषु कृतभूरि परिश्रमाः आचार्याः प्रमोद चंद्र मिश्र वर्याः अस्माकं गुरवः, तानपि अभिवन्द्य अस्य कार्यक्रमस्य ये मूल सूत्रधाराः अथवा समन्वयकाः ये सन्ति डॉक्टर बुद्धेश्वर षडंगी वर्याः, तानपि अभिवन्द्य कार्यक्रमस्यास्य संयोजकाः आचार्याः प्रशांत कुमार महला वर्याः, तानपि प्रणिपत्य इतरे ये सभायां शुश्रूषवः सन्ति तान् सर्वान् प्रणिपत्य
अप्रतिरथ सूक्तस्य वैज्ञानिकता इत्यस्मिन् विषये भवतां पुरस्तात् ईषदाचक्ष्ये। मान्याः, इदमिदानीम् अस्माभिः आचार्याणां मुखात् श्रुतं सर्वज्ञानमयो हि सः इति। सः इति तच्छब्दः वेदार्थे प्रयुक्तः। पुनश्च सर्वं वेदात् प्रसिद्ध्यति इत्यपि मनुना अभाणि। अतः सर्वज्ञानमयः अथवा यस्मात् विश्वमपि, तत्र विश्वस्य सृष्टिः अपि यस्मात् जातं, तादृशः ज्ञानराशिः ज्ञानसमुद्रतुल्यं भवति वेदः। तत्र अनेके विषयाः विवेचिताः सन्ति। ऋग्वेदे वा भवतु, यजुर्वेदे, सामवेदे, अथर्ववेदे च अनेके विषयाः तत्र तत्र विजृम्भन्ते। सूक्तसाहित्यं तेषु अन्यतममस्ति। अस्मिन् सूक्तसाहित्ये तावत् छन्दसूक्तं, ऋषिसूक्तं, देवतासूक्तं तथा च अर्थसूक्तम् इति भेदेन सूक्तानां क्रमविभागः पूर्वाचार्यैः कृतम्। तत्र आचार्याः प्रतिपादितवन्तः ये महर्षयः आसन् ते सर्वेपि वैज्ञानिकाः। तत्र ईशावास्य उपनिषदि साक्षात् श्रूयते, कविर्मनीषीः परिभूः स्वयंभूर्याथा तथ्यतो अर्थान् व्यदधाच्छाश्वतीभ्यः समाभ्यः। तस्मिन् मन्त्रे कविर्मनीषी स्वयंभू परिभू इत्यादि विशेषणान्यपि श्रूयन्ते। ते च महर्षयः मन्त्रद्रष्टारः। अत्रैव विज्ञानं स्फुरति। कथं ते स्वतपोबलेन कल्पकल्पान्तरे संघटिताः याः घटनाः तानपि संस्मृत्य उपदेशं कथं कुर्वन्ति। यतोहि ते च महर्षयः वेदस्य विषये न विलिलिखुः, अपितु तत्र उपदेशं ददुः। अतः गुरुशिष्य परंपरानुसारम् अयं वेदः एतावता वर्तते अस्माकं पुरतः। आख्या प्रवचनात् इत्यादि सूत्रे महर्षि जैमिनिना अपि प्रत्यपादि अस्मिन् विषये। भवतु नाम अद्य तावत् अस्माकं विषयः अस्ति अप्रतिरथ सूक्तम्। यद्यपि वेदे अनेकानि सूक्तानि सन्ति, समेषां सूक्तानां महत्वं वरिवर्ति, अथापि अस्य सूक्तस्यापि काचिन् महिमा वर्तते। तत्रापि वैज्ञानिकता किम्, वैज्ञानिकता तावत् कथमस्ति इति अस्मिन् विषये अपि विचारणीयं भवति। मान्याः, सर्वादौ अप्रतिरथ इति शब्दस्य श्रवणेनैव मनसि विचिकित्सा संजायते। अप्रतिरथ इति शब्दार्थः कः इति। पौराणिक आख्यायिकानुसारम् इन्द्रस्य पुत्रः एव अप्रतिरथः। क्वचित् विष्णुपुराणादिषु प्रतिरथः इत्यपि पुराण विमर्श प्रभृति ग्रन्थे ऐतिहासिककाराः अथवा समालोचकाः आमनन्ति। तर्हि नास्ति प्रतिरथः प्रतियोद्धा यस्य सः भवति अप्रतिरथः। अयं ऋषिः अस्ति। अप्रतिरथः इति कश्चित् ऋषिः। आदावेव अस्माभिः आलोचितं यत् सूक्त वैविध्यं छन्दसूक्तं, अर्थसूक्तं, ऋषिसूक्तं, देवतासूक्तम् इति। तत्र अयम् अन्तर्भवति ऋषिसूक्तम्। एकेन ऋषिणा दृष्टम् इदं सूक्तम्। कदाचित् सूक्तेषु अनेके ऋषयः अपि भवन्ति। परमेष्टि प्रजापति प्रभृतयः ऋषयः इत्यादि
तत्र तत्र उच्चारणमपि भवति, तत्र बहवः ऋषयः भवन्ति, परन्तु अप्रतिरथ सूक्ते एकः एव ऋषिः तन्नाम्ना एव इदं सूक्तं तावत् प्रवर्तते। अस्य महत्वं किं, वैशिष्ट्यं किम् अस्य सूक्तस्य? लोके अस्य व्यवहारः कुत्र क्रियते? यदि अस्य सूक्तस्य प्रयोगः वयं प्रतिदिनं कुर्मः, पाठः कुर्मः अथवा शृणुमः, तर्हि को लाभः अस्माकं? साम्प्रतिके काले अस्य सूक्तस्य तावत् समाजे किं तावन् महत्वम् इत्यादि प्रश्नाः अस्माकं मनसि ओस्फुर्यन्ते। वस्तुतः अस्य सूक्तस्य पठने शत्रुहानिः भवति। शत्रुपीडातः मुक्तिः यः वाञ्छति सः अस्य सूक्तस्य नित्यपाठः करोति चेत् तस्य महान् लाभः भवति। यथा आदित्य हृदय प्रभृतीनां प्रयोगः लोके दरीदृश्यन्ते तथैव। पुनश्च इतोपि किं वैशिष्ट्यमस्ति? अस्य सूक्तस्य पठने भगवान् इन्द्रः तुष्यति। यत्र वृष्टि अभावः अस्ति तत्र सति संभवे यदि अस्य सूक्तस्य विधिवत् पठनं, तस्य हवनादिकं यदि क्रियते, इन्द्रः तुष्यति। तृतीयं तावत् किम् अस्ति वैशिष्ट्यं? रक्षोघ्नसूक्तम् इत्यपि अस्य अपरं नाम। रक्षोघ्नसूक्तम् इत्यपि वदन्ति केचन। रक्षा करोति अस्माकं यज्ञयागादिषु ये विघातकाः, ये अरातयः, तेभ्यः यज्ञस्य संरक्षणार्थं, ये अपघातकाः सन्ति तेभ्यः यज्ञस्य संरक्षणार्थं शाला प्रवेशस्य पठनं क्रियते विद्वद्भिः, याज्ञिकैः। तेन अयं यज्ञः सुरक्षितः भवतु, विघ्नः अपगच्छतु इति। अतः एवं वैशिष्ट्यत्रयमस्ति अस्य सूक्तस्य। अत्रैव वैज्ञानिकता स्फुरति। पुनश्च अत्र संप्रदाय भेदेन पाठ परंपरायाः द्वयं दृश्यते लोके। 12 मंत्र विशिष्टः अयं तत्र इदं सूक्तम् इति ऋग्वेदीनाम् आशयः। तत्र प्रायतः आशुष्यसानो प्रभृति अमीशान् चित्तं प्रतिलोभयन्ति पर्यन्तं पाठः 12 सूक्तानामेव अप्रतिरथत्वेन प्रयोगः भवति यागे। सोमयागे अध्वर्युः यदा ब्रह्माणं प्रेषयति, प्रैषं यदा यच्छति, तदा ब्रह्मा दक्षिणस्यां दिशि गत्वा आहवनीयस्य, पूर्वस्यां दिशि चतुष्कोणाकृति आहवनीय कुण्डस्य दक्षिणस्यां दिशि गत्वा यागे प्रयोगः करोति आत्मरक्षार्थं, प्रजानां रक्षणार्थं। यतो हि राजानः यज्ञयागादिषु केवलम् आत्मकल्याणमेव न वाञ्छन्ति स्म, राष्ट्रसंरक्षणार्थं, राष्ट्रकल्याणार्थं, पशुसंरक्षणार्थं, प्रजासंरक्षणार्थं तेषां विचारः आसीत्। अतः साक्षात् ब्रह्मा एव राष्ट्रसमृद्धये रक्षणार्थं च रक्षोघ्नसूक्तम्, अप्रतिरथसूक्तं जपः करोति। जपमन्त्रत्वेन प्रयोगः अस्ति। उच्चारणं न भवति अस्य सूक्तस्य। यद्यपि इदानीन्तन काले तत्र तत्र उच्चारणं क्रियते, परन्तु वेदे जपः इति अस्ति। ब्रह्मन् अप्रतिरथ जपः इति अस्ति। तर्हि तत्र रक्षणार्थं प्रयोगः करोति मन्त्रेषु। पुनश्च शुक्लयजुर्वेदे यदि वयं पश्यामः, उभयत्र माध्याह्निनी संहितायां वा अथवा काण्व संहितायां, उभयत्र तावत् 17 मन्त्रविशिष्टः वर्तते इदं सूक्तम्। तत्र आशुष्यसानो प्रभृति तत्र मर्माणिते बर्मणा प्रभृति आन्तं यावत् 17 मन्त्रविशिष्टम् इदं सूक्तम्।
शुक्लयजुर्वेदिनः तत्र तत्र प्रयोगे कुर्वन्ति यज्ञयागादिषु विवाहे यात्रायां च कुत्रापि यात्रायां भवन्तः गच्छन्ति ततः पूर्वं निर्विघ्नतया परिसमाप्त्यर्थं यदि रक्षोघ्नसूक्तं गृहे पठित्वा बहिः निर्गच्छन्ति चेत् निर्विघ्नेन भवतां यात्रा तत्र पूर्णा भवति। एवं बहुविधं तावत् वैशिष्ट्यं वर्तते अस्य सूक्तस्य। एकैकस्मिन् मन्त्रे कथं विचाराः वर्तन्ते इति अत्र किञ्चित् अहं भवतां पुरस्तात् प्रयासः करोमि तत्र प्रतिपादयितुं। जिज्ञासा एवं भवति मनसि, विज्ञानं किमस्ति अस्मिन् सूक्ते? यतोहि एतत् सर्वं तु अस्य सूक्तस्य वैशिष्ट्यं। तत्र विनियोगप्रकारः अपि अस्माभिरालोचितम्। वैज्ञानिकता तावत् कथमस्ति अस्मिन् सूक्ते, कीदृशं विज्ञानम् अत्र विजृम्भते इति चेत् युद्धविज्ञानम् अस्मिन् सूक्ते राराजते। साम्प्रतिके काले इदानीं यद् अस्माकं स्थितिः भारतस्य अद्यतनीया या स्थितिः अस्ति सर्वैः ज्ञायते। युद्धार्थं सर्वेपि इदानीं एकमेव सोपानम् अवशिष्टम् अस्ति। उपरिष्टात् यदा आदेशः आगच्छति झटिति सर्वे प्रारम्भं कुर्वन्ति। तस्याम् अवस्थायाम् इदानीं वयं भवामः। राष्ट्र संरक्षणार्थं, देशस्य संरक्षणार्थं ये अस्माकं सीमा रक्षकाः भवन्ति, सैनिकाः भवन्ति, रणाङ्गणे कथं तेषां धैर्यं भवति, कथं ते युद्धं करिष्यन्ति इत्यादि विचाराः अस्मिन् सूक्ते वर्तते। प्रथमे मन्त्रे एव आशुष्यशानो वृषभो न भीमो भवनाघनक्षो हवनश्चरषणीनां संक्रन्दानो निमिष एकवीरः शतज्ञो सेना अजयत् साकमिन्द्राः इत्यस्मिन् मन्त्रे इषुभिः पुनश्च अग्रे वज्रः, खड्गः, सैन्यः, अश्वः, कवचः इत्यादि एते शब्दाः अग्रे पठिताः सन्ति। यदा रुद्राभिषेकं क्रियते तृतीये अध्याये तावत् अप्रतिरथ सूक्तं भवति। कवच रूपेण, रुद्रस्य कवच रूपेण, अथवा यः यजमानः अभिषेकः करोति तस्य कवचवत् इदं सूक्तं तस्य रक्षणं करोति। रक्षोघ्न सूक्तम् इति तदर्थम् अस्य नाम। तर्हि अस्मिन् मन्त्रे तावत् अप्रतिरथाख्य जपं ब्रह्मा करोति यागे। इन्द्रः परमेश्वर्योपेतः अग्निः शतं सेनाः तावत् अजयत्। कथं सः इन्द्रः अस्ति? सः वृषभः, भक्तेभ्यः कामान् वर्षयति इति वृषभः। पुनश्च सः भीमः यथा वृषभः भयङ्करः तद्वदयम् इति। यतोहि नास्ति प्रतिरथः प्रतियोद्धा यस्य सः अप्रतिरथः इति अस्माभिः विचारितम्। अत्र साक्षात् इन्द्रस्यैव विशेषणम् अप्रतिरथ इति। यद्यपि पुराणादिषु तस्य पुत्रत्वेन प्रयोगः अस्ति, तथा अस्ति अयं। शीघ्रगामी अस्ति, आशुः अत्यन्त शीघ्रगामी अस्ति, शिशानः अत्यन्त तीक्ष्णः अस्ति, वज्राद्य आयुधोपेतः इति। इदानीम् इन्द्रस्य वज्रः, इन्द्रस्य वज्रः यदस्ति तस्य उत्पत्ति यदि वयं परिशीलयामः, दधीचि महर्षेः तपोबलात् तेषाम् अस्तितः एव तस्य वज्रः वर्तते इन्द्रस्य। ते च महर्षयः तथा तपश्चक्रुः, तेन प्रभावेण अयं वज्रः अस्ति, अयम् इन्द्रः तेषाम् अस्ति एव वज्ररूपेण प्रयोगं करोति। यतोहि दिव्यास्त्रेषु प्रमुख अस्त्रत्रयमेव वर्तते। एकं तु सुदर्शनम्, अपरं तु
भगवतः इन्द्रस्य देवराज इन्द्रस्य वज्रं पुनश्च पाशुपतं भगवतः रुद्रस्य दिव्यास्त्राणां प्रयोगः महाभारते रामायणे अपि कृतमस्ति। मेघनादेन लक्ष्मणस्य कृते तत्र सुदर्शनमपि प्रेषितं, पाशुपतमपि ब्रह्मास्त्रमपि। तथैव भारते अपि दृश्यते पाशुपतादिकम् अर्जुनेन यत् तत्र सम्प्राप्तम्। अतः एतेषाम् अत्र वज्रस्य उल्लेखः वर्तते। इदानीं परकीयानां सैन्यानां कृते यथा तत्र क्षोभहेतुः समीचीनं क्रन्दनं परभयहेतुर्ध्वनिविशेषः संक्रन्दनः इति शब्दस्य अर्थः। द्वितीये मन्त्रे तावत् संक्रन्दनेनानिमिषेण जिष्णुना युत्कारेण दुश्यवरेण धृष्णुना तदिन्द्रेण जयत तत्सहध्वयुधो नर इषु हस्तेन वृष्णा इति। अस्मिन् मन्त्रे तावत् युद्धार्थिनः ये सैन्याः भवन्ति तत्र सैनिकाः भवन्ति इन्द्रेण अनुगृहीताः सन्तः अनिमिषेण जयशीलेन युद्धकारिणा तत्र दुश्शक्येन भीतिरहितेन इषुहस्तेन बाणादि आयुधोपेतेन च तत्र अभिमत वर्षकेण भवन्तु इति भाष्यार्थः वर्तते। युद्धे एते सैन्याः परकीय सैन्यान् दृष्ट्वा पलायनं न कुर्वन्तु, सधैर्येण अग्रे गच्छन्तु इति तत्र प्रेरकत्वेन अयं मन्त्रः प्रयुक्तमस्ति। स इषु हस्तैः शनिशङ्गीभिर्वशी सग्गसरष्टा सयूध इन्द्रो गणेन सग्गसरष्टदित्सोः मपावाहु सद्युग्रधन्वा प्रतिहिताभिरस्ता इत्यस्मिन् मन्त्रे तावत् इषुहस्तैः तत्र अयम् इन्द्रः एव परबलं स्ववशं करोति तथा अत्र प्रयोगः वर्तते। परबलं यदस्ति तत् स्वबलं करोति। अयं तावत् विषयः बाली इत्यत्र अस्माभिः रामायणे अस्माभिः दृष्टं। बाली कृते अयं प्रयोगः अस्ति यत् सः परबलं स्वबलं करोति स्म। तस्य पुरतः न कोऽपि योद्धा स्थातुं तत्र असक्तः आसीत्। अत्र अयम् इन्द्रः तादृशः सामर्थ्यवान् अस्ति इति कृत्वा परबलं स्वबलं करोति। पुनश्च योद्धॄन् परकीय भट्टसमूहेन संसृष्टा सम्यक् मिश्रितो भवति, मिश्रीभूय च विजृम्भाद्यस्त्र प्रयोगान् करोति। इदानीं कदाचित् खरदूषण इत्यनयोः विषये यदा वाल्मीकि रामायणे वयं पठामः, भगवान् मर्यादा पुरुषोत्तम श्रीरामः मोहिनी अस्त्र प्रयोगं तत्र कृतवन्तः खरदूषणयोः कृते। तत्र किं जातं, मोहिनी अस्त्रे सर्वेपि परस्परम् आत्मानं राम इव मन्वानः परस्परं हत्या कृतवन्तः। ये तत्र सैनिकाः सन्ति सर्वेपि रामतुल्याः सञ्जाताः। अतः परस्परं युद्धं कृत्वा तत्र तेषां पराजयः जातः। अत्र इन्द्रः अपि तथैव दिव्यास्त्रान् प्रयोगः करोति इति वर्णना वर्तते अस्मिन् मन्त्रे शत्रून् जेतुम्। इदानीं मिसैल् इत्यादीनां प्रयोगः क्रियते। तस्मिन् स्थाने यत्र यथा अस्माभिः कंप्यूटर् मध्ये सेटिंग कुर्मः तथा सः गच्छति, तस्मिन् स्थाने पतति। इदानीं मन्त्रप्रयोगे तथा बाणानां प्रयोगः आसीत् रणाङ्गणे तदानीन्तनसमये। उत्तरायाः गर्भे अभिमन्युः आसीत्। अयम् अन्यत्र कुत्रापि आसीत् अश्वत्थामा। ततः मन्त्रबलेन प्रयोगः कृतवान् ब्रह्मास्त्रस्य। ब्रह्मास्त्रं तथा तस्मिन् स्थाने गत्वा यथा पतेत् तथा प्रयोगः कृतवान्। विशिष्य व्यक्तिविशेषे तथैव अत्रापि बृहस्पते परीदीयावाधौमानः प्रभञ्जन् सेनाः प्रमृणो युधा जयन् अस्माकौ मेध्यवितारथानाम्
चतुर्थे मंत्रे तावत् तथाविध हे इन्द्र त्वं रथेन परिदीय सर्वतो गच्छ। कीदृशः इन्द्रः अस्ति? रक्षसां हन्ता अपबाधमानः अस्ति, अपनयन्ति तथा बाधमानः इति भाष्यकाराः लिखन्ति। परकीयाः प्रकर्षेण भग्नाः कुर्वन् प्रकर्षेण हिंसकः जयन् सर्वत्र विजयमानः आविता। पश्यन्तु कथमस्ति वैज्ञानिकी विचारः। यदस्त्रं प्रयुक्तम् अनेन सर्वान् तत्र ये सैनिकाः आसन्, परकीय सेनाः, तान् सर्वान् निकृन्तय इति आदिष्टवान्। तत्सर्वं कृत्वा पुनः आगच्छति स्वतुणीरे। अस्माकम् अपि तथा भवतु इति यजमानः प्रार्थयति। यत् सामर्थ्यमस्ति, ये अस्माकं शत्रवः सन्ति तेषां विनाशः भवतु, अस्माकं तेजोऽपि वृद्धिर्भवतु, अग्रे अस्माकं विजयः भवतु इति आशय। यतोहि शत्रुकृते आदावेव अस्माभिः विचारितं यथा आदित्यहृदय प्रभृतीनां प्रयोगः लोके भवति तथैव अस्य सूक्तस्यापि शत्रुदमनार्थम् अस्य सूक्तस्य प्रयोगः क्रियते। समग्रेऽस्मिन् सूक्ते पंचमे मंत्रे तावत् वलविज्ञाय स्थवीरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वास होजाजयित्रामिन्द्ररथमातिष्ठ गोवित् इति अस्ति। अस्मिन् मन्त्रे तावत् हे इन्द्र त्वं जयशीलं रथम् आतिष्ठ। तथा भूत्वा परकीयं सामर्थ्यं विजानाति इति वलविज्ञायः इति अस्ति। पुरतः ये वर्तन्ते तेषां बलम् अयं जानाति इति वलविज्ञाय इति इन्द्रस्य विशेषणमस्ति। पुनश्च सः स्थविरः अस्ति, पुरातनः अस्ति। तं प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठतातिं वर्हिषदग्स्वर्विदम् इति सोमयागे तत्र शुक्लयजुर्वेदे सप्तमाध्याये अयं मन्त्रः प्रयुक्तो वर्तते। तत्रापि इन्द्रस्य स्तुतिः कथं वर्तते? पुरातनः भृग्वादयः भृग्वङ्गिरादयः यथा स्तुवन् तथैव हे इन्द्रः वयमपि इदानीन्तनाः यजमानप्रभृतयः ऋत्विजः स्तुतिं तत्र वयमपि कुर्मः इति। प्रत्नथाः पूर्वथाः विश्वथाः इमथाः इत्यादि बृहज्येष्ठाभ्यां तिलतातिलौ च छन्दसि इति सूत्रं तातिल प्रत्यययुक्तः भूत्वा प्रत्नथा पूर्वथा इत्यादि विचाराः तत्र वर्तन्ते। अतः स्थविरः अत्यन्त पुरातनः, पुरातनैः अपि स्तुतः इति। प्रवीरः शूरेषु अप्यतिशूरः अयम् इन्द्रः अस्ति। अत्यन्त बलवान् अस्ति इति तस्य प्रशंसा अत्र श्रूयते। अभितः ये वीराः शुराः भटाः सन्ति, अभितः सत्त्वानः परिचारकाः प्राणिनः यस्य असौ सः अभिसत्त्वा सः गां भूमिं बिन्दते लभते इति गोवित् इति अस्ति। गोत्रभिदं गोविदम् इत्यादि विचारः इदानीम् आगच्छति। षष्ठे मन्त्रे गोत्रभिदं गोविदं वज्रौ बाहुञ्जयन्तमजमप्रमृणन्तमोजसा इमग्गोसा जाता अनुवीरयध्वमिन्द्रग्गो सखायो अनुसग्गोरभध्वम्। अत्र इन्द्रस्य कृते स्तुतिः एवं वर्तते। समान जन्मानः अस्मदीयाः ज्ञातयः ये भवन्ति ते सजाताः। यूयं वीरयध्वम् इन्द्रस्य अनन्तरं ये वीराः भवन्तु। अयमपि तत्र अयम् इन्द्रः पुरतः वीरः शूरः भवतु, पश्चात् यूयं शूरा भवत इति उभयविध प्रार्थना अत्र वर्तते। अयमिन्द्रः कथमस्ति? गोत्रभिद् अस्ति। गोत्रभिदं गोत्रान् तावत् पर्वतान् भिनत्ति इति गोत्रभित्। पुनश्च अयं गोविदम् इति अस्ति। गौः ग्माज्मा च क्षमा क्षाक्ष्मा इत्यत्र गो इति पृथ्वीनामसु पठितः शब्दः। पृथिव्याः पालकत्वेनापि अत्र इन्द्रशब्दस्य स्तुतिः वर्तते, इन्द्रस्य स्तुतिः वर्तते। अतः गोविदम् इति अस्ति। वज्रो बाहौ यस्य सः वज्रबाहुः। एवं अत्र अस्मिन् तत्र अस्मिन् मन्त्रे इन्द्रस्य
विशेषणानि तस्य स्तुतिः वर्तते। सः तथा पराक्रमी अस्ति, रणाङ्गणे तथा तस्य पराक्रमं सः प्रदर्शयति इति विचारः वर्तते। अभिगोत्राणि सहसागाः मानोदयो वीरः शतमन्युरिन्द्रः दुश्यवनः प्रतानाशाला युध्योऽस्माकं अवतु प्रयुत्सु इत्यस्मिन् मन्त्रे तावत् अयमिन्द्रः युत्सु प्रकृष्टेषु युद्धेषु अस्माकं सेनाः अवतु रक्षतु इति अस्ति। एवमेव अयमिन्द्रः कीदृशः अस्ति? गोत्राणि युद्धक्षेत्राणि शीघ्रं गाहमानः प्रविशन् दयारहितः वीरः ये तावत् शूराः सन्ति। अयं तावत् इन्द्रः बहुक्रोधयुक्तः सन् दुश्यवनः च्यावयितु दुश्शक्यः परकीयसेनानाम् अभिभविता इति मन्त्रे प्रयोगः वर्तते। ये परकीयसेनाः सन्ति तेषां कथं संहारः करोति उग्ररूपं धृत्वा अत्यन्तः क्रोधयुक्तः सन्, तथा प्रयोगः सप्तमे मन्त्रे वर्तते। अष्टमे तावत् इंद्र आसान् नेतां बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमाः देवसेनानाम् अभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रम् इति। अस्मिन् मन्त्रे तावत् याः सेनाः अस्मद् अनुग्रहार्थं वैरिषु गच्छन्ति, कदाचित् युद्धे एवमपि भवन्ति, वैरिषु गत्वा इदानीं गुप्तचराः भवन्ति, उभयत्र नाम अस्माकं प्रतिपक्षेऽपि ते भूत्वा अस्माकं कृते सन्देशं प्रेषयन्ति। अस्माकम् अनुग्रहार्थमेव, अस्माकं कल्याणार्थमेव ये अस्माकं सैन्याः परसैन्येषु वर्तन्ते तेषां कृते आसां सेनानाम् इन्द्रः नेता भवतु। बृहस्पतिः या च दक्षिणा देवी यश्च यज्ञः यश्च एतेषाम् एकैकः पुरः एतु पुरतो गच्छतु इति। इदानीम् अस्मिन् मन्त्रे इन्द्रः अस्माकं ये सेनाः अस्माकं कल्याणार्थं परसेनासु वर्तन्ते तेषां रक्षकः भवतु। यः बृहस्पतिः अस्ति, वाचस्पतिः अस्ति, वाक्पतिः इत्यादि विशेषणैरावृत्तः अस्ति, सोऽपि अस्मान् रक्षतु अवतु इति विशेषः इति विचारः अस्मिन् मन्त्रे वर्तते। तर्हि परकीयसेना विषये अपि कथं तत्र युद्धकौशलं कथमस्ति पश्यन्तु। अस्माकं सेना कथं सेनायां भवन्ति, तेषामपि रक्षणार्थं कथं स्तुतिः वर्तते। र इति आधुनिककाले इदानीं वयं ब्रुमः। इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुताग्नो शर्ध उग्रम् महामानसां भुवनस्य वानां घोषो देवानां जयतामुदस्थात्। नवमे मन्त्रे तावत् वृष्णः कामस्य वर्षिणः राज्ञः राज्यं कुर्वतः आदित्यानाम् अदितिपुत्राणां मरुतां शर्धः वलं युद्धेषु शत्रूणां भीतिप्रदं भवतु इति। अत्र अदितिपुत्राणां विषये विचारः नवमे मन्त्रे आगतम्। कदाचित् तत्र शुक्लयजुर्वेदे कर्मसंहितायाम् अस्मिन्नेव अध्याये अन्तिमे अनुवाके 49 मरुद्गणानां वर्णना वर्तते। ईदृं च न्याद्रं च सदृं च प्रतिसदृं च मितश्च सम्मितश्च सहाराः इत्यादि मन्त्रेषु तस्मिन् अनुवाके 49 मरुद्गणानां विषये विचारः वर्तते। एतेषाम् उत्पत्ति प्रसङ्गः वामनपुराणे पुनश्च विष्णुपुराणे अपि लभ्यते। भागवते अपि क्वचित् मरुद्गणानाम् उत्पत्ति प्रसङ्गः समायाति वृत्रासुरवधादि प्रसङ्गे। ततः पूर्वं कथम् अयमिन्द्रः वृत्रं महनत् इत्यत्र आगच्छति अयं प्रसङ्गः। तर्हि अदितिपुत्राः इदानीं साक्षात् केवल इन्द्रः एव युद्धं न करोति। तत्र युद्धसमये यदा यदा इन्द्रस्य प्रभावः किमपि जनयितुं सः इच्छति तेन साकं तस्य इतरे भ्रातरः अपि भवन्ति, मरुद्गणाः इति कथ्यन्ते। उत्तरस्यां दिशि ते रक्षकाः भवन्ति।
अतः अस्मिन् मन्त्रे तावत् अदितिपुत्रैः साकं कथमयम् इन्द्रः युद्धे रणाङ्गणे कथं परकीयसेनान् भिनत्ति इति विचारः अस्मिन् मन्त्रे विजृम्भते। अग्रे तावत् उद्धर्षय मघवन्नायुधान्यत्सत्त्वानां मामकानां मनाग्ंसि उद्वृत्रहन् वाजिनां वाजिनान्यद्रथानां जयतां यन्तु घोषाः इत्यत्र अस्मिन् दशमे मन्त्रे तावत् हे मघवन् हे धनवन् इन्द्र अस्मदीयानि उद्धर्षय परकीयेभ्यः उत्कृष्टानि कृत्वा अस्मान् हर्षय इति। मदीयानां तत्र प्राणिनः उत्कृष्टानि कृत्वा हर्षय। वृत्रहन् हे वृत्रहन् वैरिघातिन् अश्वानाम् अस्मदीयानां वाजिनानि शीघ्रगमनानि उत्कृष्टानि कृत्वा हर्षय। अत्र रथानाम् अस्मदीयानां घोषाः उद्यन्तु महान्तो ध्वनयः उद्गच्छन्तु इति विचारः भाष्यकारैः कृतम्। वस्तुतः अस्मिन् मन्त्रे इदानीम् अक्षौहिणी सेना विषये यदा विचारः भवति, अश्वातिक पदातिक रथातिक इत्यादि विचाराः, अत्र गजातिकानां विषये वर्णना वर्तते। अश्वयुक्ताः ते रथवः ते रथाः तावत् अस्मदीयानां घोषाः महान्तो ध्वनयः उद्गच्छन्तु इति। पुनश्च तेषां संरक्षणार्थमपि विचारः वर्तते वाजिनाम् अश्वानां। यतोहि ते च अश्वाः यदि संरक्षिताः न भवन्ति रथोऽपि तस्ततः भवेत्। अतः रथादीनां पुनश्च अश्वादीनां संरक्षणार्थम् अत्र विचारः अस्ति। अग्रे तावत् अस्माकमिन्द्रः संवृतेषु ध्वजेष्वस्माकं या इषावस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्तस्मां उदेवा अवताहवेषु। एकादशे मन्त्रे तावत् युद्धार्थं परसैन्यगतेषु ध्वजेषु समृतेषु सम्यक् प्राप्तेषु सत्सु रक्षितेति शेषः। तदानीम् अस्माकं याः इषवः अस्मदीयैर्मुक्ताः ताः परसैन्यानि बध्यन्तु। अस्माकं ये वीराः सूराः भटाः परकीय भटेभ्यः उत्कृष्टाः भवन्तु। अपि च हे देवाः हवेषु युद्धेषु अस्मान् यूयम् अवत रक्षत इति विचारः। इदानीं निरुक्ते सप्तमे अध्याये दैवतकाण्डे देवता तत्व निरूपण प्रसंगे आत्मा अश्वः आत्मा रथः आत्मा वाणाः इत्यादि निरुक्तकाराः लिखन्ति। केवलं ते च देवाः एव देवतुल्याः इति न, तेषाम् अश्वाः अपि देवतुल्याः, रथाः अपि देवतुल्याः, वाणाः अपि देवतुल्याः इति। अस्मिन् मन्त्रे तावत् ध्वजस्यापि विचारः अस्ति। अस्माभिः सर्वैरपि ज्ञायते यदा कर्णः अर्जुनस्य कृते महाभारतयुद्धे तत्र सर्पास्त्रं यदा प्रयुक्तं तक्षकस्य, तदानीं ध्वजस्य तत्र ध्वजे कपिध्वजः आसीत् अर्जुनस्य। तत्र झटिति भगवान् श्रीकृष्णः आदिदेश आदिष्टं सम्प्राप्य कपिना झटिति तत् पातालीकृतवान्। यदा कपिना पातालीकृतं खाण्डववनं ध्वंसः जातः तेन अस्त्रप्रयोगेन। अतः ध्वजस्यापि सामर्थ्यं तथा भवति युद्धे रथे। रथस्य संरक्षणार्थम् अवयवभूतः मुख्यावयवभूतो भवति ध्वजः। मन्दिरादिष्वपि अस्माभिः दृश्यते ध्वजः एव रक्षकः समग्रस्यापि मन्दिरस्य। अस्मिन् मन्त्रे तावत् ध्वजस्य संरक्षणार्थं, रथस्य संरक्षणार्थम्, अश्वादीनां संरक्षणार्थं पुनः स्तुतिः एकादशे मन्त्रे श्रूयते। भगवतः रुद्रस्यापि नीलसूक्ते अपि वयं यदा पश्यामः आदावेव प्रथमे अनुवाके मानो महान्तमुतमानो अर्धकं मान उक्ष्यन्तमुतमान उक्षितं मानो वधेः पितरं मोतमातरं मानः प्रियास्तनो रुद्रैरिषः इति उक्त्वा
मानस्तोकेतन ये मान आयुषी मानो गोषु मानो अश्वेषु रीरिषः इति साक्षात् श्रूयते। मारीरिषः हिंसा तत्र माकार्षि इति मा कुरु इति। अश्वानां कृते गजानां कृते गौ प्रभृतीनां कृते अतः अस्माकं ये पशुधनाः धनानि सन्ति तेषां कृते संरक्षणार्थं तत्र तत्र स्तुतिः वेदे वर्तते। अस्मिन् मन्त्रे तावत् ध्वजस्य रथस्य अश्वस्य अपि संरक्षणार्थं स्तुतिः वर्तते। अमीशान् चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यपुवे परेः अभिपरेः निर्दाह हृत्सु शोकैरन्धेनामितरास्तमसा सचन्ताम् इत्यस्मिन् मन्त्रे हे अप्स्वे सर्वव्यापनशीले इन्द्रसेने अमीशाम् येषां शत्रूणां चित्तानि चेतांसि प्रतिलोभयन्ति विमोहयमानां त्वं तत् शत्रुसम्बन्धिनी अङ्गानि गृहाण। पश्यन्तु, आदावेव अस्माभिः चर्चा कृतं मोहिनी अस्त्र विषये। अस्मिन् मन्त्रे तथा अस्ति। अस्माकं ये शत्रवः सन्ति, शत्रूणां चित्तानि चेतांसि यानि सन्ति विमोहयमानां त्वं तत् शत्रुसम्बन्धिनी अङ्गानि गृहाण इति अस्ति। तादृशम् अस्त्रम् आसीत्। आज्ञाकारी अस्त्राण्यासन्, तेषां प्रयोगः युद्धे तथा भवति स्म। एवमेव अभितः परतरान् शत्रून् गृहीत्वा प्रगच्छ इति। धृष्टद्युम्नस्य शिरः तस्मिन् स्थाने पतेत् यत्र सः तस्य शिरः पतति तत् स्थानं झटिति भस्मीभूतः भवति इति तथा निर्णयः आसीत्। अतः भगवता आदिष्टम् अर्जुनं यत् तस्य शिरः तस्यैव पितृचरणानां क्रोडे अंके पततु इति। अर्जुनः तथैव शिरं तत्र चिच्छेद। पुनश्च तत्र गत्वा सः पपात तस्य पितुः क्रोडे, तत्र नीत्वा पातितवान्। अतः अत्र पश्यन्तु कथमस्ति। अंगानि गृहाण, पुनः अग्रे किमुच्यते, अभितः परतरान् शत्रून् गृहीत्वा प्रगच्छ इति। तान् शत्रून् अपि अमुक अमुक स्थले नीत्वा तत्र प्रक्षेपं कुरु इति, रणाङ्गणात् बहिः कुरु इति। तादृशाः तत्र शत्रवः ये सन्ति तेषां विदारणम् एवं भवतु इति युद्धविज्ञानम् अस्मिन् मन्त्रे 12 मन्त्रे एवं विचारितो दृश्यते। शत्रुसम्बन्धिनी हृदयान्यपि शोकैः भस्मीकुरु इति आदेशः अस्ति। ततः ते अमित्राः तेऽपि शत्रवः अन्धेन तमसा तीव्रान्धकारेण सचन्तां समवेताः संगताः भवन्तु इति। अतः शत्रु विमर्दनाय परकीय सैन्यानां संहारार्थम् अस्मिन् मन्त्रे बाणप्रयोगादीनां विचारः वर्तते। 13 मन्त्रे तावत् अवसरष्टापराः पतसरौ ये ब्रह्मा सघोषिते गच्छामितरान् प्रपद्य स्वमामीशां कञ्चनोच्छीषः इत्यस्मिन् मन्त्रे तावत् शरौये हे शरौये इति तत्र इन्द्रस्य विशेषणमस्ति। अस्माभिर्मुक्ताः सति परापत सहसा परसैन्ये पतिता भव पतित्वा तावत् अमित्रान् शत्रून् गच्छ प्राप्नुहि प्राप्य च प्रपद्यस्व शत्रूणां मध्ये किंच पुरुषम् अवशिष्टं मा कुरु सर्वानपि जहि इत्यर्थः। नाम अवशिष्टं किंचिदपि न भवेत्, तथा शत्रुशून्यं कुरु इत्यादेशः। प्रेताजयतानर इन्द्रो वशर्मा यच्छतु उग्रावः सन्तु बाहवो नाधृष्या यथा सथ। अत्र हे नरः अस्मदीयाः पुरुषाः परसैन्यं प्रकर्षेण गच्छ, तत्र विजयं प्राप्नुत, युष्मभ्यं जयप्रयुक्तं सुखं यच्छतु, यूयम् अनाधृष्याः असथ केनापि अतिरस्कार्या भवथ, युष्माकं बाहवः भुजदण्डाः उग्राः उद्गूर्णायुधाः सन्तु इति। ये स्वसैन्याः सन्ति तेषां कृते मनोबल प्रदानाय धैर्य संपादनाय अयं मन्त्रः एवमस्ति। तत्र भवन्तः सशक्ताः भूत्वा परसैन्येषु पराक्रमं भवन्तः प्रदर्शयन्तु इति एवं विचाराः।
अग्रे तावत् 15 मंत्रे असौ यासेना मरुतः परेषामभ्यैति न ओजसा स्पर्धमाना तांगूहतमसा पौरते न यथामि अन्यो अन्यन्न जानन् इति अस्ति। अत्र कथमस्ति विचारः? हे मरुतः, यूयं शत्रूणां या प्रसिद्धा सेना अभिलक्ष्य आगच्छति, कीदृशी सेना? ओजसा बलेन स्पर्धमाना, स्पर्धा कुर्वाणा तां सेनाम् अपगतकर्मणा अंधकारेण संवृताम् आच्छादिताम् अपलपिताम् कुरुत। व्यूहादीनां विषये वर्णना वर्तते। महाभारते तावत् क्रौञ्च व्यूहः, गरुडव्यूहः, त्रिशूलव्यूहः, चक्रव्यूहः, गदाव्यूहः इत्यादि बहूनां व्यूहानां प्रयोगः कृतमस्ति। प्रसिद्धं तावत् चक्रव्यूह विषये सर्वेपि जानन्ति। अस्मिन् मन्त्रे मरुद्गणानां कृते, मरुद्गणाः ये सन्ति तेषां कृते स्तुतिः वर्तते। ये परकीयाः सेनाः तत्र आगच्छन्तः सन्ति आक्रमणार्थं, तेषां मध्ये प्रविश्य व्यूहादीनां तथैव भवति प्रयोगः। सेनादि तत्र पुरतः ये भवन्ति अस्माकं प्रतिपक्षे, तेषां मध्ये प्रविश्य विदीर्णं कुर्वन्ति। यतो हि पुरतः तथा सामर्थ्यं न भवति रणाङ्गणे। व्यूहादि रचना द्वारा तेषां तत्र परास्तम अथवा पराजयं झटिति भवितुमर्हति। अतः अस्मिन् मन्त्रे व्यूहादीनां रहस्यं तत्र प्रकाशितमस्ति, स्फुटितमस्ति। अग्रे तावत् यत्र वाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मा यच्छतु विश्वाः शर्मा यच्छतु। 16 मंत्रे तावत् यस्मिन् युद्धे वाणाः परैर्मुक्ताः सम्पतन्ति तश्चेतश्च सम्भूय पतन्ति कुमाराः विशिखा इव इति दृष्टान्तः। यथा शिखारहिताः मुण्डितमस्तकाः विकीर्णकेशाः वा अत्यन्तं वालाश्चपलाः सन्तः इतश्चेतश्च गच्छन्ति तद्वत्। तथा तेषां मध्ये कोलाहलं कुरु यथा ते इतस्ततः संभवेयुः। प्रयोगः कथमस्ति? यत्र वाणाः सम्पतन्ति कुमारा विशिखा इव इति। विशिखा विगतशिखा इति। यथा बालाः चपलाः इतस्ततः भवन्ति तथा तेऽपि भवन्तु। नाम तेषां मतिः भ्रमयुक्तः भवतु। मतिभ्रमो भूत्वा ते इतस्ततः गच्छन्तु, नाम अंधकारे निपतन्तु। मार्गमपि न पश्यन् तत्र यथा ते न जानीयुः। व्यवहारादि ज्ञानमपि ज्ञानशून्यं यथा ते भवेयुः तथा प्रयोगः अस्मिन् मन्त्रे वर्तते। मरुद्गणानां कृते स्तुतिः अस्ति। व्यूहादीनां कृत्वा तेषां मध्ये प्रविश्य एवम् उत्पातं रचयन्तु इति। अग्रे तावत् अस्ति विचारः। अस्मभ्यं तावत् शर्म जय प्रयुक्तं सुखं यच्छतु। कीदृशः अयमिन्द्रः अस्ति? तत्तत् उचित मन्त्रज्ञः। यतो हि मन्त्रेणैव प्रयोगः भवति दिव्यास्त्राणाम्, अतः सः उचित मन्त्रज्ञः अस्ति। अखण्डित शक्तिः परकीय सर्वप्राणिघाती अयमिन्द्रः शर्म यच्छतु इति। यतो हि साक्षात् युद्ध समये यदि मन्त्रः न स्मर्यते मन्त्रबलमपि नश्यति। इदानीं कर्णः अपि ब्रह्मास्त्रस्य प्रयोगं जानाति स्म, परन्तु समयः तथा आसीत्, स्थितिः तथा आसीत्। भगवतः परशुरामस्य शापवशाद्वा तदानीम् अयं विस्मृतवान्। तस्मिन् समये झटिति पार्थेन प्रयुक्तं ब्रह्मास्त्रम्। सोऽपि स्मृतवान्, परन्तु मन्त्रस्मरणं न जातम्। अतः युद्ध समये यदि साक्षात् वाणादीनां प्रयोग समये, दिव्यास्त्राणां प्रयोग समये अनभिज्ञः कश्चित् भवेत् चेत् सः मन्त्रप्रयोगेण वाणप्रयोगं कर्तुं न प्रभवेत्। अतः अत्र अयमिन्द्रः तदा तदा सम्यक् वाणप्रयोगम् अस्त्रप्रयोगं युद्धे करोति इति कृत्वा
तत्तत् उचितमन्त्रज्ञः इति अस्मिन् मन्त्रे प्रयोगः वर्तते। युद्धविज्ञाने अयमपि एकः प्रमुखः अंशः। समुचिते काले मन्त्रस्य स्मरणम्। अग्रे तावत् अन्तिमे मन्त्रे मर्माणि ते वर्माणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् पुरोर्वरीः यो वरुणस्ते कृणोतु जयन्तन्त्वानु देवा मदन्तु। मन्त्रे तावत् तब मर्माणि, हे यजमानः तब मर्म छादयामि इति अस्ति। यजमानस्य रक्षणार्थम् अयं मन्त्रः। उपलक्षणत्वेन यजमानः शब्दः प्रयुक्तः। अस्माकं समेषां रक्षणाय इदं सूक्तम्। तत्र सोमः राजा अमृतेन मरणनिवारकेणापि कवचविशेषेण त्वाम् आच्छादयतु यथा वरुणः तुभ्यं वरीयः अन्यदिया अधिकात् अपि अत्यन्तम् अधिकं कृणोतु इति अस्ति। जयन्तम् इत्यत्र विजयं प्राप्नुवन्तं त्वाम् अनुमदन्तु अनुकूलाः भूत्वा ते च देवाः हृष्यन्तु इति। नाम ये देवाः समाहुताः अस्मिन् यज्ञे, यतोहि अग्निचयन प्रकरणं प्रचलति। सोमयागे तावत् 12 मन्त्रविशिष्टः मन्त्रजपः आसीत्। तत्र तु आसुष्यशानु प्रभृति अमीशान् चित्तं पर्यन्तमेव अप्रतिरथस्य प्रयोगः सोमयागे अध्वर्युणा प्रैषः तत्र यदा प्रयच्छति अयम् अध्वर्युः तदा ब्रह्मन् जपः 12 मन्त्रस्य। अस्मिन् अग्निचयन प्रकरणे आहवनीयस्य पुरतः भूत्वा अयं ब्रह्मा 17 संख्याकान् मन्त्रान् तत्र जपानुष्ठानं करोति। अन्तिमे तावत् ये देवाः समाहुताः ते अस्माकं रक्षणे तत्परशीलाः भवन्तु। कवचरूपेण इदं सूक्तम् अस्मान् रक्षतु इत्यादि विचारः न केवलम् अस्माकं प्रजा पुत्र पशु प्रभृतीनां सर्वेषां कृते रक्षणं भवतु इति विश्वकल्याणात्मकं तत्र विचारः अत्र स्फुरति। एवं यजमानः तत्र सम्प्रार्थ्य पश्चात् कर्मणि प्रवृत्तः भवति। एतावता अप्रतिरथ सूक्तस्य यागे कथं विनियोगः अस्ति, तत्र युद्ध विज्ञानं कथमस्ति, कस्मिन् मन्त्रे के विचाराः तत्र विचारिताः इत्यादि यथा शास्त्रं यथामति भवतां पुरस्तात् प्रतिपाद्य विरम्यते विस्तरात्। धन्यवादाः, नमस्काराः। धन्यवादाः दुर्गाचरणदत्त महोदयः। भवन्तः सम्यक् रूपेण अत्र अप्रतिरथ सूक्तस्य वैज्ञानिकताम् अत्र उपस्थापितवन्तः। आलोचना प्रसंगे तत्र सूक्तानां भेदविषये तत्र छन्दसूक्तम्, अर्थसूक्तम्, ऋषिसूक्तम्, देवतासूक्तम् इति सूक्तानां भेदविषये अत्र भवन्तः उक्तवन्तः। तत्र अप्रतिरथ सूक्तम् इति शब्दस्य कः अर्थः अस्मिन् विषये प्रतिपादनावसरे इन्द्रस्य पुत्रः अप्रतिरथः प्रतिरथो वा इति उच्यते। पुनश्च अस्य निर्वचन विषये नास्ति प्रतिरथः यस्य स अप्रतिरथः कश्चन ऋषिविशेषः। ऋषिसूक्तेषु अन्तर्भुक्तम् इदम् अप्रतिरथ सूक्तम्। अत्र एक एव ऋषि, यतोहि माने एकस्मिन् सूक्ते बहवः ऋषयः भवितुम् अर्हन्ति, परन्तु अत्र एक एव ऋषि। अस्य सूक्तस्य किं तावत् वैशिष्ट्यं, कुत्र व्यवहारः, को लाभः, किं महत्त्वम्, अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। अस्य सूक्तस्य पठने शत्रुहानिः भवति इति प्रथमम् अस्य वैशिष्ट्यं। पुनः इन्द्रः तुष्यति यत्र वृष्टिः न भवति। अस्य सूक्तस्य पठनेन तत्र वृष्टिः भवति इति भवन्तः अत्र प्रतिपादितवन्तः। पुनश्च रक्षोदन सूक्तम् अस्य अपर नाम इति भवान् अत्र प्रतिपादितवान्। अर्थात् इदं सूक्तं रक्षां करोति, यज्ञादीन् अपघातकेभ्यः रक्षति इदं सूक्तम् इति हेतोः यज्ञ रक्षार्थम् इदं वा अस्य सूक्तस्य पठनं तत्र कर्तव्यम्। सम्प्रदाय भेदे अस्य पाठद्वयम् इति तत्र प्रतिपादितवन्तः भवन्तः। अस्मिन्
सूक्ते तत्र 12 मंत्र विशिष्टाः वा इदं सूक्तं 12 मंत्र विशिष्टम् इति ऋग्वेदिनः वदन्ति। पुनश्च तत्र 17 मंत्र विशिष्टम् इति शुक्ल यजुर्वेदे अपि प्रतिपादितमस्ति। तत्र यज्ञ रक्षार्थम् अस्य सूक्तस्य तत्र प्रयोगः भवति इति अत्र भवान् प्रतिपादितवान्। अस्य सूक्तस्य कथं वैज्ञानिकता अस्मिन् विषये भवन्तः सम्यक् अत्र प्रतिपादितवन्तः। अत्र प्रतिपादितम् अस्ति युद्ध विज्ञानम्। अत्र कथं तत्र प्रथम मन्त्रे ये शब्दाः तत्र वज्र शब्दस्य खड्ग शब्दस्य प्रयोगः वर्तते, इदं तत्र कवच इति शब्दस्य अपि प्रयोगः वर्तते। इदं सूक्तं तत्र कवच रूपेण तत्र प्रयोगः भवति। पुनश्च इन्द्रः युद्धसमये तत्र कथं शत्रूणाम् उपरि विजयं प्राप्तवान्, तस्य इन्द्रस्य ये बाजानि विशेषणानि अत्र प्रयुक्तानि सन्ति, वृषभः, भीम, अप्रतिरथः, तत्र अस्मिन् विषये भवन्तः आलोचितवन्तः। अत्र अप्रतिरथस्तु साक्षात् इन्द्र एव। कुत्रचित् पुराणे इन्द्रस्य पुत्र अप्रतिरथत्वेन वर्णितं वर्तते, परन्तु अत्र मन्त्रे प्रथम मन्त्रे तत्र साक्षात् इन्द्र एव अप्रतिरथः इति भवान् अत्र उक्तवान्। तत्र वज्रस्य उत्पत्ति प्रसङ्गः अपि अत्र भवान् प्रतिपादितवान्। दिव्यास्त्रेषु अस्माकं युद्धशास्त्रे तत्र दिव्यास्त्राणि सन्ति। दिव्य अस्त्रेषु तत्र सुदर्शनं, वज्रं, पाशुपतं वा तत्र ब्रह्मास्त्रं कथं तेषां प्रयोगः भवति अस्मिन् विषये तत्र भवन्तः सम्यक् उक्तवन्तः। पुनश्च तत्र द्वितीय मन्त्रस्य आलोचनावसरे रामायणे रामचन्द्रः खरदूषणयोः वधार्थं कथं मोहिनी मन्त्रस्य प्रयोगं कृतवान् अस्मिन् विषये अपि भवान् सूचितवान्। तत्र मन्त्रबलेन ब्रह्मास्त्रस्य कथं प्रयोगः भवति, यथा इदानीं मिसैल् प्रभृतीनां तत्र रिमोट कंट्रोल माध्यमेन वा रिमोट माध्यमेन प्रयोग व्यवस्था दृश्यते, तथैव अस्माकं वैदिके काले वा महाभारत समये तत्र दिव्यास्त्राणाम् अपि मन्त्रबलेन कथं प्रयोगः अभवत् अस्मिन् विषये भवान् अत्र उक्तवन्तः। अत्रैव वैज्ञानिकता वर्तते। यथा तत्र वयं जानीमः, तत्र रामायणे पुष्पक विमानस्य प्रसङ्गः वर्तते। तत्र रावणस्य मनसः वा मनसा सह पुष्पक विमानस्य कश्चन सम्बन्धः आसीत्। रावण कुत्र गमिष्यति यदा स चिन्तयति तदा विमानं झटित्येव तत्र गच्छति। अर्थात् इदानीं यथा वयं रिमोट माध्यमेन दूरदर्शनयन्त्रस्य वा टीवी इत्यस्य तत्र उन्मोचनं वयं कुर्मः, तत्र अनयोर्मध्ये नास्ति कोऽपि तारस्य संयोगः, तथापि तत्र टीवी उन्मोचनं भवति। तथैव रावणस्य मनसा सह तत्र पुष्पक विमानस्य एतादृश कश्चन कंडक्टर आसीत्, जेन तस्य चिन्तनेन तस्य विमानस्य गतिः अभवत्। तथैव मंत्र माध्यमेन कथम् अस्त्राणां प्रयोगः भवति अस्मिन् विषये भवन्तः अत्र सम्यक् आलोचितवन्तः। पुनश्च अस्मिन् प्रसंगे तत्र इन्द्रस्य यानि विशेषणानि सन्ति, इन्द्रस्य गोत्रभित् एकं विशेषणं वर्तते, पर्वतान् भिनत्ति इति, गोविदं, वज्रबाहु, एवं प्रकारेण इन्द्रस्य यानि विशेषणानि सन्ति तस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। पुनश्च युद्ध कौशलम् अस्मिन् सूक्ते तत्र युद्धस्य कौशल विषये सम्यक् आलोचनं वर्तते। पुनश्च अक्षौहिणी सेना विषये तत्र निरुक्ते दैवतकाण्डे ध्वजस्य कथं सामर्थ्यं वर्तते अस्मिन् प्रसंगे महाभारते तत्र कर्णेन तत्र नागास्त्रस्य प्रयोग कथं प्रयुक्तं कर्णेन अस्मिन् विषये भवन्तः अत्र आलोचितवन्तः। मन्दिरे ध्वजस्य वैशिष्ट्यम् अस्मिन् विषये अपि भवान् अत्र आलोचितवान्। पुनश्च अस्मिन् प्रसंगे तत्र हिंसा न करणीया, गजानां कृते, अश्वानां कृते वा पशूनां कृते तत्र कथं हिंसा
भवति इदानीं समाजे तत्र हिंसा कथं न करणीया अस्मिन् विषये तत्र अत्र सूक्ते स्तुतिः विद्यते। तत्र जयद्रथस्य शिरः कथं तस्य पितुः क्रोडे वा अङ्के अपतत् अस्मिन् प्रसङ्गे तत्र महाभारते प्रसङ्गम् अपि अत्र भवान् उपस्थापितवान्। एतत् सर्वं सम्यक्तया भवन्तः प्रतिपादितवन्तः। शत्रुविमर्दनाय अस्य मन्त्रस्य साधारणतः प्रयोगः भवति। तत्र अत्र वैज्ञानिकता कथं वर्तते, तत्र युद्धे कथं व्यूहरचना भवति। महाभारते यथा चक्रव्यूह, क्रौञ्चव्यूह, गरुडव्यूह इत्यादीनां बहूनां व्यूहानां तत्र वर्णनं वर्तते। यदि प्रतिपक्षी वा यदि वयं सम्यक् व्यूहरचनां कर्तुम् असमर्थाः तर्हि अस्माकं पराजयः सुनिश्चितः। इति हेतोः युद्धकौशलं कथं तत्र भवेत् अस्मिन् विषये अस्मिन् सूक्ते सम्यक् आलोचितं वर्तते। व्यूहादीनाम् अत्र सूत्रे प्रतिपादितम् अस्ति। अस्माकं समेषां रक्षार्थम् अस्य सूक्तस्य प्रयोजनं वा अस्माभिः इदं सूक्तं पठनीयं समेषां रक्षार्थम् इति अस्य सूक्तस्य सारांशत्वेन अत्र भवन्तः उक्तवन्तः। इति हेतोः मन्ये अत्र ये सर्वे गवेषकाः सन्ति, मार्गनिर्देशकाः सन्ति, तेषां महान् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। इदानीम् अस्माकं भारतस्य स्थितिः या वर्तते, यदा कदाचित् युद्धः भवितुम् अर्हति, अस्मिन् अवस्थायाम् अत्र इयम् आलोचना अवश्यमेव युक्तिपूर्णा वर्तते। इति हेतोः व्यासश्री परिवारपक्षतः भवतां कृते अहं साधुवादं कृतज्ञतां विनिवेदयामि। अत्र बहवः तत्र शोधछात्राः सन्ति, मार्गनिर्देशकाः सन्ति। यथा अहम् अत्र पश्यामि, अत्र अस्माकं रायगंज विश्वविद्यालयात् अतनुवाढ्य महोदयः, तत्र चन्दन महान्ति महोदयः, डॉक्टर सुनीता बर्मन महोदया, श्री जगन्नाथ संस्कृत विश्वविद्यालयात् प्रकाश चंद्र मिश्र महोदयः, तत्र केरलतः इंदिरा कृष्ण कुमार के तत्र संयोजिताः सन्ति। गुजरात प्रदेशतः प्रीति पुजारा महोदयः, तत्र अस्माकं पूर्णचंद्र उपाध्याय महोदयः, अस्माकम् आचार्यः प्रमोदचंद्र मिश्र महोदयः अत्र संयोजिताः सन्ति। रामशंकर सत्पथी महोदयः, संजय रथ महोदयः, सुमन पंडा महोदयः, अत्र सुनंदा दे महोदय अत्र सर्वे संयोजिताः सन्ति। इति हेतोः व्यासश्री परिवार पक्षतः अत्र उपस्थितेभ्यः सर्वेभ्यः अहं साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि। आगामिनि भानुवासरे अस्माकं कः कार्यक्रमः भविष्यति अस्मिन् विषये यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् ते कृपया अत्र सूचयन्तु। आचार्य प्रशांत कुमार महला महोदयेभ्यः अपि धन्यवादं वितरामः। अत्यन्त शोभनतया अस्माकं दुर्गाशरणरथ महोदयः एव वैज्ञानिकताम् उपस्थापितवन्तः। दुर्गाशरणरथ महोदयः इदानीं भारत पाकिस्तान अनयोः कदाचिदपि युद्धं भविष्यति, तत्र ये तावत् आत्मरक्षार्थं यत्नं कुर्वन्ति अवश्यमेव अस्माकं दुर्गाशरणरथ महोदयानां वचनानुसारेण रक्षोघ्न सूक्तम् इदं पठित्वा आत्मरक्षां कुर्वन्तु, देशस्य रक्षां कुर्वन्तु। वस्तुतः बहु नामेव तत्त्वानाम् अत्र वर्णनमस्ति। ततः दुर्गाशरणरथ महोदयस्य उपस्थापनं, ततः च सारांशकथने वाक्पटुतां प्रदर्श्य सर्वान् आनन्दितवन्तः अस्माकं महला महोदय संयोजकाः। सर्वेभ्यः साधुवादं ज्ञापयामि। आगामिनि भानुवासरे तथैव वैदिकतत्त्वमुद्रेण कृते व्याख्यानं भविष्यति। इदानीं शान्तिपाठस्य कालः। अस्माकं पण्डा महोदयः पण्डा महोदयः सन्ति यदि तर्हि शान्तिमन्त्रम् उपस्थापयन्तु, अन्यथा प्रकाश चंद्र मिश्र महोदय सम्प्रार्थ्यन्ते अद्य तैव शान्तिमन्त्रम् उपस्थापयन्तु। हरिः ओम्। सर्वेभ्यो नमो नमः। शुभ सन्ध्या। ओम जय शांति, अंतरिक्षगम शांति, पृथिवी शांति,
आपः शान्तिः ओषधयः शान्तिः वनस्पतयः शान्तिः विश्वे देवाः शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समेहस्य ततो न अभयं कुरु सन्नहं कुरु प्रजाभ्यो भयं नः पशुभ्यः हरिः ओम् शुभ संध्या सर्वेभ्यो नमो नमः अस्तु इदानीम् अन्म्यूट् कुर्वन्तु विश्वकल्याणार्थमेव अवश्यं प्रार्थनां करिष्यामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः ॐ जयतु भारतम् जयतु भारतम् जयतु अनुसन्धानम् जयतु व्यापारः सर्वेभ्यः नमो नमः शुभ संध्या नमस्ते नमस्ते बोल कहलो बहुत बोल कहलो ଆଜ୍ଞା ଆଜ୍ଞା sir। ଆପଣଙ୍କ ସମସ୍ତଙ୍କ ଆଶୀର୍ବାଦ ରୁ ସାର୍। भवतः दत्ता ଆମେ ୟା ପରେ ଗୋଟେ ସୌତ୍ରାମଣି ଜାଗ ଉପରେ ଗୋଟେ ଡିସ୍କସନ କରିବା 19 ଆଜ୍ଞା ଆଜ୍ଞା ସାର୍। ସୌତ୍ରାମଣ୍ୟମ୍ ସୁରାମ ସୌତ୍ରାମଣି ଆଜ୍ଞା ସାର୍ ସୌତ୍ରାମଣି ବି ସେ ଦି ପ୍ରକାର ଗୋଟେ ହଉଛି ଚରକ ସୌତ୍ରାମଣି ଆଉ ଗୋଟେ କୋକିଳ ସୌତ୍ରାମଣି। ଆଚ୍ଛା ଚରକ ସୌତ୍ରାମଣି ଟା ବର୍ତ୍ତମାନ ଲୋକରେ ପ୍ରଚାର ହଉଛି, କୋକିଳ ସୌତ୍ରାମଣି ଟା ଲୋପ ହେଇଗଲାଣି। ଯୋଉ ବାକ୍ୟଟା ଆପଣ କହିଲେ ସୌତ୍ରାମଣିୟାମ ସୁରାମ ପିବେତ୍, ସେ କୋକିଳ ସୌତ୍ରାମଣିର କୋକିଳ ସେଇଟା ତ ସୌତ୍ରାମଣି ଏଇଠି ଫଲଉ ବର୍ଜ୍ୟ। ये दुर्गा ଆଜ୍ଞା ए मंत्रटा ये संख्याटा कोन ना एटा को माने वेदर केते अमुक धमके जो परे लेखा रहे कि जो मंत्र संख्या ଏଇଟା ଆପଣ ଯଦି କାନୁନ ଶାଖାରେ ऋग्वेदर ଶୁଣନ୍ତୁ, କାନୁନ ଶାଖାରେ ଯଦି ଦେଖିବେ 18 ଅଧ୍ୟାୟ 4th ଅନୁବାକରେ ମାଧ୍ୟାହ୍ନିନ ସଂହିତାର 17 ଅଧ୍ୟାୟ 33 ନମ୍ବର ମନ୍ତ୍ରରୁ 21 ପର୍ଯ୍ୟନ୍ତ ଅଛି। 33 ରୁ 21 ଆଉ- ମଝିରେ ଅଛି ଏଇଟା ଠିକ